अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी फिजी प्रधानमन्त्री राबुका इत्यनयोः नवदिल्ल्याम् अद्य भवेत् मेलनम्। राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अपि सम्मिलेत् राबुका इत्यसौ। देशयोः सम्बन्धाः दृढताम् आप्नुयुः। अद्य प्रभृति द्विदिवसीय प्रवासार्थं गुजरात राज्यं गच्छेत् प्रधानमन्त्री नरेन्द्र मोदी। अहमदाबाद नगरे नगर विकास मार्गोर्जा रेल विद्युदादि सम्बद्धानां प्रायः 5,500 कोटि रूप्यकाणां विकास परियोजनाः समुद्घाटयेत् प्रधानमन्त्री। अंतरिक्षयात्री अथ ग्रुप कैप्टन इत्युपाधिभूषितः शुभांशु शुक्लः अद्य स्वगृहजनपदं लखनऊ नगरं प्राप्नुयात्। स्वागतार्थं विशेषसज्जा तत्र कृता अस्ति। मुख्यमंत्री योगी आदित्यनाथः शुभांशोः सम्माननं कुर्यात्। हिमाचल प्रदेशस्य 10 जनपदेषु अद्य अतिवृष्टेः नारङ्गवर्णीय सञ्चेतना। सर्वे विद्यालयाः महाविद्यालयाः च तत्र पिहिताः। उत्तराखण्ड राजस्थान राज्ययोः अपि अतिवृष्टिपरायां सञ्चेतनायां प्रशासनं कटिबद्धम्। एशियावर्तिन्यां लक्ष्यवेध प्रतियोगितायां भारतस्य कीर्तिः। ऐश्वर्या प्रताप सिंह तोमरः 50 मीटर राइफल 3 पोजिशन इत्याख्यायां स्पर्धायां जितवती स्वर्णपदकम्। फिजी गणराज्यस्य प्रधानमन्त्री सितिवेनी लिगामा-मादा राबुका इत्यसौ त्रिदिवसीये भारतप्रवासे अस्ति। फिजी प्रधानमन्त्रिणः राबुका इत्यस्य एषा प्रथमा भारतयात्रा अस्ति। सितिवेनी लिगामा-मादा राबुका इत्यसौ अद्य राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अथ प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलेत्। मेलनात् पूर्वं राबुका इत्यसौ राजघट्टे महात्मगान्धी समाधौ पुष्पाञ्जलिम् अपि अर्पयेत्। गतदिने तावत् फिजी प्रधानमन्त्री केन्द्रीयमन्त्रिणम् अथ भारतीय जनता पार्टी दलस्य राष्ट्रियाध्यक्षेण जेपी नड्डा इत्यनेन मिलितवान्। अवधानयोग्यं यत् 2023 मे मासे प्रधानमन्त्री मोदी फिजी यात्रावधौ पोर्ट मोरेस्बी इत्यत्र फिजी प्रधानमन्त्रिणा राबुका इत्यनेन मिलितवान् आसीत्। फिजी प्रधानमन्त्रिणः एषा यात्रा देशयोः दीर्घकालिकान् स्थायि सम्बन्धान् द्योतयति इति। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति गुजरात राज्यस्य द्विदिवसीयं प्रवासं कुर्यात्। असौ गुजरात राज्याय प्रायः 5,500 कोट्यधिकराशिसमन्वितानां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। प्रधानमन्त्रिणः एतस्याः यात्रायाः अवधौ आधारभूतसंरचनापराणां परियोजनानां शुभारम्भः भवेत्। असौ अद्य अहमदाबादस्थिते खोडलधाम प्राङ्गणे एकां विशालजनसभाम् अपि सम्बोधयेत्। सहैव गुजरात राज्ये विद्युत् वितरण सञ्जालस्य आधुनिकीकरणार्थं 1,000 कोट्यधिकरूप्यकाणां परियोजनानाम् उद्घाटनमपि कुर्यात्। केन्द्रीय गृहमन्त्री अमित शाहः ह्यः दिल्ली विधानसभायाम् आयोजिते ऑल इंडिया स्पीकर्स कॉन्फ्रेंस इत्याख्ये सम्मेलने सहभागितां कृतवान्। एतस्मिन् अवसरे अमित शाहः विठ्ठलभाई पटेल वर्यस्य मूर्त्यां श्रद्धासुमनानि अर्पितवान्। गृहमन्त्री अमित शाहः तत्र विठ्ठलभाई पटेल वर्याधृतां प्रदर्शनीम् उद्घाटितवान्, अवलोकनं च कृतवान्। प्रदर्शन्यां विठ्ठलभाई पटेल वर्यस्य जीवनं, तदीयं संसदीय योगदानम् अथ स्वतन्त्रता संग्रामे तदीय भूमिकायाम् अवधानं कृतम्। सम्मेलने राज्यसभायाः उपसभापतिः हरिवंश नारायण सिंहः, केन्द्रीय मंत्री गजेन्द्र सिंह शेखावतः अथ किरेन रिजिजुः, पूर्व लोकसभाध्यक्षा मीरा कुमारः, दिल्ल्याः उपराज्यपालः विनय कुमार सक्सेना इत्यसौ अथ च दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ च सम्मिलिताः अभवन्। द्विदिवसीये एतस्मिन् सम्मेलने राज्यानां विधानसभाध्यक्षाः उपाध्यक्षाः चापि सहभागिनः सन्ति। एतस्मिन् क्रमे विठ्ठलभाई पटेल वर्य सम्बद्धा परिचयचिटिका अपि लोकाय तत्र अर्पितं गता।
गृहमन्त्री अमित शाहः ऑल इंडिया स्पीकर्स कॉन्फ्रेंस इत्याख्ये सम्मेलने देशस्य स्वर्णिमेतिहासतः स्वर्णिम भविष्यं यावत् उल्लेखं कृतवान्। सहैव विधानसभाध्यक्षं प्रति आग्रहं कृतवान् यत् दिल्ली विधानसभायां महापुरुषैः कृतानां भाषणानां प्रतिलिपिः समग्र देशस्य विधानसभासु संकलिताः स्युः, येन देशस्य युवानः विधायकाः च प्रेरणां प्राप्नुयुः। केन्द्रीय गृहमन्त्री एतस्मिन् एव अवसरे संसदि अथ विधानसभासु गतिरोधादिक्रमे चिन्ताम् अपि प्रकटितवान्। असौ उक्तवान् जनहितार्थं सदनेषु सार्थकः संवादः नितराम् आवश्यकः इति। हम एक निष्पक्ष मंच अपने अपने प्रदेश की जनता की आवाज के लिए रखें। एक निष्पक्ष बहस पक्ष और विपक्ष के द्वारा हो, इसको हम सुनिश्चित करें और सदन की कार्यवाही विधानसभा के नियमों के अनुसार, लोकसभा राज्यसभा के नियमों के अनुसार हो, इसके लिए हम आग्रही बने, क्योंकि विचार मंथन ही ये लोकतंत्र में जनता की समस्याओं के निवारण का सर्वश्रेष्ठ माध्यम है। केन्द्रीय संसदीय कार्यमंत्री किरेन रिजिजू ऑल इंडिया स्पीकर्स कॉन्फ्रेंस इत्यत्र उक्तवान् संसत् अथ विधानसभाः संसदीय लोकतन्त्रे केन्द्रबिन्दुत्वेन भवन्ति, तस्मात् संसदः विधानसभानां च सुचारुतया प्रवर्तनं सञ्चालनं वा अत्यावश्यकम्। किरेन रिजिजू उक्तवान् विपक्षतः प्रशासनस्य आलोचनां कर्तुं प्रभवति, परं विधायिकार्येषु तदीय बाधोत्पादनेन स्पष्टं भवति यत् देशे कार्यं भवेत् इत्येतत् विपक्षीयाः न इच्छन्ति, एतच्च सर्वथा अनुचितम् इति। पार्लियामेंट्री डेमोक्रेसी में पार्लियामेंट और असेंबली ही केंद्र बिंदु है। यहाँ देश का सोच विचार वहां सम्मिलित होकर के झलकता है। अगर पार्लियामेंट ठीक से नहीं चलेगा, असेंबली ठीक से नहीं चलेगा, तो आप सोच लीजिए लोकतंत्र पर कहीं ना कहीं सवाल निशाना खड़ा हो जाएगा। पार्लियामेंट और असेंबली चलना और वो भी जीवंत, वाइब्रेंट होना बहुत जरूरी है। रक्षा मंत्री राजनाथ सिंहः राजधान्यां दिल्ल्यां गगनयात्रिणां सम्मानने आयोजितं समारोहं सम्बोधितवान्। असौ गगनयानाभियानम् आत्मनिर्भर भारतस्य यात्रायाः नूतनाध्यायत्वेन ख्यापितवान्। जब हम भारत की स्पेस जर्नी की ओर देखते हैं तो हम पाते हैं कि हमारा कंट्रीब्यूशन केवल स्पेस में उपग्रह भेजने तक सीमित नहीं है। आज भारत चंद्रमा से लेकर मंगल ग्रह तक अपनी उपस्थिति दर्ज करा चुका है। आज भारत गगनयान जैसे मिशंस के लिए भी पूरी तरह तैयार है। साथियों, मैं इसे केवल तकनीकी उपलब्धि के रूप में नहीं देखता, बल्कि आत्मनिर्भर भारत का वह नया अध्याय है जहां हम विश्व की बड़ी स्पेस पावर्स के बीच पूरे गर्व के साथ खड़े हो रहे हैं। कार्यक्रमावधौ ग्रुप कैप्टन इत्युपाधिभूषितः सुभांशु शुक्लः एक्सियोम मिशन 4 इत्येतदन्तर्गतम् अन्ताराष्ट्रियान्तरिक्षकेन्द्रस्य यात्राविषयकान् स्वीयान् असाधारणानुभवान् विज्ञापितवान्। Sometimes, doubting yourself whether you are good enough or your decisions are good enough or whether you belong in the group where you're talking about. But I think Air Force picked me up from that position and brought me to where I am today, and I think that has been very transformational for me. रेल विभागस्य पश्चिमवर्तिनि अहमदाबाद मण्डले 55 किलोमीटर परिमितायां हिम्मतनगर खेडब्रह्मा इत्येतस्यां नवीनायां ब्रॉड गेज लाइन इत्यस्यां पट्टिकायाम् अथ प्रायः 15 किलोमीटर मिते लाखाबावल कानालुस खण्डे गतिपरीक्षणम् अथ CRS इति निरीक्षणं सफलतापूर्वकं सुसम्पन्नम्। एतन्मध्ये अधिकारिणः रेलपथस्य सांकेतिकपथस्य अथ सुरक्षामानकानां सूक्ष्मविधिना परीक्षणं विहितवन्तः। एतयोः खण्डयोः रेलयानम् अधिकाधिकम् एकहोरायां 20+ किलोमीटर मितेन वेगेन संचाल्य गतिपरीक्षणं कारितं गतम्। एतस्मिन् सन्दर्भे रेलमन्त्री अश्विनी वैष्णवः एक्स इत्यस्मिन् सामाजिकसञ्जालपटले दृश्याङ्कनं प्रकाशितवान्। समग्रे हि विश्वे भारतस्य कीर्तिस्थापकः अन्तरिक्षयात्री शुभांशु शुक्लः अद्य लखनऊ-नगरे स्वकीयं गृहं प्रति गच्छति। तस्य आगमनस्य अवसरे उत्तरप्रदेशस्य राजधान्यां लखनऊ-नगरे भव्यतया सज्जताः सञ्जाताः। विमानस्थानके तस्य भव्यं स्वागतं भवेत्। एतदनु असौ पथप्रदर्शिन्यामपि सम्मिलितः भवेत्।
एतदनन्तरं मध्याह्ने 3:30 ग्रुप् कैप्टेन् इत्युपाधिविभूषितः शुभांशुशुक्लः मुख्यमन्त्रिणा योगी आदित्यनाथेन समं मेलनं कुर्यात्। एतस्य अनन्तरं सायं 4:00 लोकभवने तस्य सम्मानने कार्यक्रमः अपि सुनिश्चितः अस्ति। अवधेयं यत् एक्सियम् 4 इत्येतस्य अभियानस्य प्रमुखः सदस्यः असौ अथ अन्ताराष्ट्रियान्तरिक्षसंस्थानस्य स्थानकं सम्प्राप्य भारताय कीर्तिमानमसौ संस्थापितवान्। निर्वाचनायोगः बिहारराज्ये विधीयमानस्य विशेषगहनपुनरीक्षणस्य SIR इत्यस्य अन्तर्गतं साम्प्रतं यावत् प्रायः प्रतिशतं 98 मितानां मतदातॄणां प्राप्तप्रतिवेदनानां विषये सूचनां प्रख्यापितवान्। आयोगेन सूचितं यत् जून मासस्य 24 दिनाङ्कात् समारब्धे एतस्मिन् नैर्वाचनिकाभियाने अधुना यावत् आहत्य 2.98% संख्याकानां मतदातॄणां प्रतिवेदनानि सङ्गृहीतानि सन्ति। हिमाचलप्रदेशस्य 10 जनपदेषु अद्य अतिवृष्टेः नारङ्गवर्णीया सञ्चेतना ऋतुविज्ञानविभागेन प्रकाशिता अस्ति। तत्रत्याः सर्वे विद्यालयाः महाविद्यालयाः च पिहिताः सन्ति। तावत् उत्तराखण्ड राजस्थान राज्ययोः अपि अतिवृष्टिपरायां सञ्चेतनायां सत्यां प्रशासनं कटिबद्धं दृश्यमानम्। परश्वः गणेशचतुर्थी भविष्यति। तावत् अस्मात् प्रसिद्धपर्वणः प्राक् मुम्बईनगर्यां प्रसिद्धस्य लालबाग के राजा इत्येतस्याः गणेशप्रतिमायाः प्रथमं दर्शनं भक्तैः कृतम्। मुम्बईमहानगरे ह्यः सायङ्काले अस्याः श्रीगणेशप्रतिमायाः यवनिका तत्र अनावृता, अपि च भक्ताः प्रतिमायाः अस्याः दर्शनमपि कृतवन्तः। लालबाग च राजा इति केवलम् एका प्रतिमा न, प्रत्युत मुम्बईनगरवास्तव्यानां जनानाम् आस्थायाः, कलायाः, उत्सवधर्मितायाः च प्रतीकभूतः अस्ति। एशियावर्तिन्यां लक्ष्यवेधप्रतियोगितायां भारतस्य कीर्तिः जातः। ऐश्वर्यप्रतापसिंहतोमरः 50 मीटर् राइफल 3 पोजिशन् इत्याख्यायां स्पर्धायां स्वर्णपदकं जितवान्। तावत् कजाखस्तानदेशस्य शिमकेन्ट् नगरे आयोजितायाः लक्ष्यवेधप्रतियोगितायाः अन्त्यचक्रे ऐश्वर्यतोमरः चीनदेशस्य झाओ वेन्यू इत्येतं पराजितवान् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।